वक्रतुण्ड महाकाय सूर्यकोटिः समप्रभ निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् गुरुभ्यो नमः। अस्मद्गुरुभ्यो नमः। अस्तु। तर्हि अद्य वयं 13, 14, 15 इत्येतेषां श्लोकानाम् रचनां विषये पश्यामः। त्रयोदशं श्लोकं उद्घाटितं वा? त्रयोदशः श्लोकः कः अस्ति भवतां पुस्तके? मम पुस्तके 2 श्लोकौ स्तः। 13 numbers. 13th I have 2 shlokas. शिक्षा बुक मध्ये Which one you have? मम पुस्तके 94 संख्या 94 महोदय। 94 इति वा? मम ततः श्वेतै हयैर्युक्तै तदेव खलु? महती स्यन्दने स्थितौ। अस्तु, तदेव खलु प्रीतेश महोदय, भवतां पुस्तके अपि तदेव अस्ति खलु? सर्वेषां पुस्तके एकमेव भवेत्। हिंदी हिंदी में विच वन यू हैव? ततः श्वेतैः हयैर्युक्तैः महती स्यन्दने स्थितौ, इज दैट द वन यू हैव? 13th श्लोक। 13th श्लोक Malini Mode has the same book. You can. Let me share the book. Nitish Mode is chapter 5. I think you have to look. Chapter 5 वा? दृश्यते वा? आं दृश्यते महोदय। अस्तु, so this is the one that I have. पञ्चमः पाठः। ततः श्वेतैः हयैः युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ दध्म is the क्रियापदम्। अस्तु, तर्हि किं चिन्तितं श्लोकस्य विषये? पदविभागः कः? अदृष्ट्वा वदतु। पुस्तके तु सर्वम् अस्ति एव। अदृष्ट्वा वदतु। पुस्तकं क्लोज करोतु, पिदधातु। कः वदति? ततः श्वेतैः हयैः युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवः च एव दिव्यौ शङ्खौ प्रदध्मतुः। उत्तमं। तर्हि सन्धयः के? दीपक महोदय वदतु। के सन्धयः दृश्यन्ते? श्वेतैः हयैः युक्ते
इति विसर्गसन्धि भवति श्वेतैर्हयैर्युक्ते इति तर्हि के पदानि तत्र सन्ति, कानि पदानि सन्ति? श्वेतैः अधिकं हयैः अधिकं युक्ते इति तत्र किम् पद अभवत्? श्वेतैर्हयैर्युक्ते इति तर्हि विसर्गस्य रेफः खलु? विसर्गस्य रेफः विसर्गस्य अभवत्। रेपः भवति श्वेतैः तत्र विसर्गः न भवति, तत्र रेफः आगच्छति. सो हयैर्युक्ते हयैर्युक्ते इति अस्ति. तस्मात् अनन्तरम् एनी अदर् सन्धि? पाण्डवश्चैव पाण्डवाश्चैव पाण्डवश्च प्लस् एव वृद्धि पाण्डवश्च प्लस् एव एण्ड् वाट् एल्स्? and पाण्डवः प्लस् च पाण्डवश्च तत्र कः सन्धिः? सकारादेशः प्रथमं हा सकारादेशः प्रथमं तर्हि कः सन्धिः? किं भवति? पाण्डवः च इति अस्ति. तर्हि तत्र किं भवति? सकारादेशः भवति हा। पाण्डवस् इति भवति पाण्डवस् प्लस् च इति श्रुत्वसन्धि भवति पाण्डवः च तत्र विसर्गस्य प्रथमं सकारः भवति. सकारः भवति पाण्डवस् प्लस् च देन् श्रुत्वसन्धि भवति तत्र एकः भेदः अस्ति. श्वेतैः हयैः इति उदाहरणं नयामः. श्वेतैः इति अस्ति. तत्र श्वेतैः अत्र विसर्गः यः अस्ति तस्मात् तस्मिन् स्थले प्राक् सकारः अभवत्. तत्र सकारः आसीत् बिकास् देर् इस् अ भिस् प्रत्ययः. ओके, तत्र भिस् इति सुप्रत्ययः. सो देर् इस् सकारः, पूर्वमेव सकारः आसीत्. सकारस्य रुत्वम् एण्ड् रुत्वं नाम रु इति अभवत्. रु इत्यस्य रेफः अभवत्. सो नौ इट् इस् श्वेतैर् वित् रेफ. ओके, श्वेतैर् and then hayaihi. So then join it, shvetair hayaihi. But here pandavah chaiva, pandavah cha ityatra api. Malini bhagini कृपया म्यूट करोतु भवतः. Sorry. I don't know why from your side there is a continuous sound. So now it is good. So pandavah cha तत्र अपि विसर्गः अस्ति खलु. विसर्गः तु अधुना दृश्यते. तस्मात् प्राक् विसर्गः मूले तु सर्वदा सकारः एव अस्ति. ओके, तत्रापि पाण्डवस् इति आसीत्. पाण्डवस्, देन् सकारस्य ससजशुरुः देट् ऋत्वं, रु इत्यस्य रेफः, रेफस्य विसर्गः. ओके, नौ विसर्गस्य सकारः. So there are few more steps involved in when it is visargasya sakarah. And when it is visargasya repah, actually it is not visargasya repah. Visargasya sthane, before the visarga there was repah. Got it? There is a small subtle difference. If you don't understand this, it's okay. But there is a difference in these two. Pandavah cha atra visargah अस्ति, दृश्यते. पाण्डवः इति वकारोत्तर विसर्गः अस्ति. विसर्गस्य अधुना सकारः भवति. We transform the visarga into sakara. But श्वेतैः हयैः अत्र किं भवति? मूलतः सकारः आसीत्. प्रत्येकस्य विसर्गस्य मूलतः सकारः एव अस्ति. तत्र कानिचन सोपानानि सन्ति. तत्र रेफ आगच्छति. रेफात् अनन्तरं विसर्गः भवति. Exactly that step, just before the visarga there is a refa step. That refa we have to catch and join the two. So you don't have to take the visarga and then visargasya refa iti nasti. That is the difference. Okay, visargasya refa iti nasti. Visargasya sthale, visargat prak, visargat purvam, there was a refa. That is the difference. Okay. So Pandavah cha. Atra Pandavah visargasya sakarah. Then Pandavas cha. Then what happens?
स्तोश्चुनाश्चुः स्तोश्चुनाश्चु उत्तमम् श्रुत्वसन्धिः स्तोश्चुनाश्चुः श्चुत्वं भवति किं भवति श्चुत्वं सो पाण्डवश्चैव एण्ड् देन् पाण्डवश्च एव पाण्डवश्चैव वृद्धिसन्धिः मालिनी भगिन्या उक्तं मालिनी भगिनी अवगतं वा विसर्गस्य सकारः इति अवगतं वा ओ सॉरी what I did what was that page number 94 right I Okay. will. I won't unmute because lot of construction work going on, sir. There is a lot of Oh. commotion is there, so I won't. Okay, no problem. That's okay. So, and then last is chaiva, cha eva, pandavascha eva. That is chaiva. Okay. Okay. So the next step is tatparyam. Tatparyam is just the samanya artha. Who can say samanya artha? Adrishtva vadatu. कः वदति हितेश महोदय वदतु सामान्यः अर्थः तात्पर्यं तात्पर्यं नाम सामान्य अर्थः roughly what do you see out of this shloka is that तात्पर्यं ततः तदन्तरं ततः इत्युक्ते तदन्तरं माधवः पाण्डवः च एव कृष्ण एंड पांडवा also divyau shankau pradhatmatu blew the conch is it shankau pradhatmatu ततः श्वेतैः अयैः युक्ते महति यन्दने स्थितौ श्वेतैः is white haya is हयै न जानामि हयै ashvah अश्वः horse oh so white by the white horses then Hmm. by the white horses mahati Here it is not by the white horses श्वेतैः हयैः युक्तः स्यन्दनः इति अस्ति श्वेतैः युक्तैः श्वेतैः हयैः युक्तः स्यन्दनः इति अस्ति और स्यन्दनं maybe I don't know स्यन्दनः वा स्यन्दनं वा now स्यन्दन इत्यस्य विशेषणं भवति श्वेतहययुक्तः so श्वेतहययुक्तः स्यन्दनः और श्वेतहययुक्तं स्यन्दनं तस्य सप्तमी विभक्ति स्यन्दने so this is स्यन्दने Syandan isn't it chariot, ratha? Because yeah. down. Yes. Okay. नपुंसकलिङ्गं महोदय oh so माधवः पाण्डवः स्थितौ कस्मिन् स्थितौ श्वेतैः हयैः युक्ते स्यन्दने हाँ अस्तु अधुना सम्पूर्णम् अर्थं वदतु so then after establishing in the ratha which is embellished by what white horses white horses ratha after establishing in them Madhva and Pandava blew the conch both blew the conch दिव्यौ शङ्खौ प्रदध्मतुः so godly divyau so Shri Krishna along with the Pandavas they stationed or what do you say steady in one in the Mahati Syandane Mahati is also a Visheshanam so how is the Syandanam Shvetahaya Yuktaha apicha Mahan Syandanam Syandana is what Napunsaka va नपुंसकलिङ्गं महोदय Napunsakalinga. Okay. So Shweta Hayayuktam Mahat Syandanam. Iti bhavati. Syandana ityasya visheshanadvayam asti atra. And since Syandane iti saptami vibhaktyam bhavati, atah tasya visheshanadvayam api saptamyam.
अस्तु सो महती श्वेत श्वेतैः हयैः युक्ते श्वेतहययुक्ते महति स्यन्दने स्थितौ कौ पाण्डव माधवः पाण्डवश्च and Krishna, Arjuna. Krishna and Pandavas. दिव्यौ शङ्खौ पा प्रदद्मतुः पाण्डवः इति एकवचनमी भवति महोदय हा सो तत्र पाण्डवः अर्जुनः इति अर्जुनक उपलक्षण्यार्थम् हा अस्तु करेक्ट सो अर्जुन पाण्डवः अत्र सूचयति। अर्जुनः इति अर्थे अर्जुनः च पाण्डवः नाम्ना अर्जुनः इति पाण्डवः इति ओके देन् वाक्यविश्लेषणं तत्र प्रदध्मतुः इति अस्ति प्रदध्मतुः इति कीदृशं क्रियापदं कीदृशं तस्य व्याकरणं भवति एनी ऐडिया प्र इति उपसर्ग दद्मतुः दध्मतुः तर्हि किम् अस्ति तस्य व्याकरणम् एनिबडी हेस् थॉट अबाउट इट लिट् लकारः वा पुरातन लङ् वा लिट् इति it is lit lakarah yeah it's lit lakarah yes it is since there are two so prathama purushah dvivachanam okay so dhma iti I think dhma is the dhatuh let me check dhma iti dhatuh oh I'm share karomi khalu अष्टाध्यायी अपि दृश्यते वा न महोदय नाम no this is different from FCC अस्तु धमा इति धातुः DHMAA धमा शब्दाग्नि संयोगयोः इति धातुः भुवादि परस्मैपदी धमा इति धातुः सो तस्य लिट् लकारः पश्यामः चेत् दध्मौ दध्मतुः दध्मुः इति भवति तस्य प्र इति उपसर्गः सो इफ यू add that plus sign is there खलु तत्र add प्र इति सो प्रदध्मतुः इति प्राप्नुमः स्क्रीन् न अवगतं वा दृश्यते स्क्रीन् न दृश्यते स्क्रीन् न दृश्यते I have to stop this and then share the one that one okay can we share multi screens in Zoom you have to just share the stop complete this and desktop that's what you stop can bring that screen to the screen menu. I'm not that techno savvy So just you have to pull down to if you have two screens you can move that one to other screen where you're sharing now okay I will try it or you can click the plus sign here and then I think you can go to Ashtadhyayi from here after the अधुना Shiksha शिक्षा बुक् दृश्यते वा आम दृश्यते अधुना दृश्यते वा न नास्ति अस्तु अधुना शेयर करोमि I will try that plus sign and all right now no time for that so dhma iti dhatu adhuna drishyate iti manye खलु dhma iti धातुः तत्र प्लस साइन इति अस्ति खलु प्लस इति साइन अस्ति तत्र प्र इति उपसर्ग तत्र योजयामः सो प्र प्लस धमा इति धातुः now you get pradhma now you go to the lit lakara प्रदध्मतुः द्विवचनं प्र display results I didn't do okay now प्रथमति प्रथमतः प्रथमन्ति लिट् लकारः पश्यतु प्रदध्मौ प्रदध्मतुः प्रदध्मुः right astu so that is that pradadhmatuh so there are two Pandava that is Arjuna and
Madhava. Krishna. So pradadmatuhu. Then what else? Shvetaihi, hayaihi, this is all very simple. Tritiya bahuvachanam, right? Yukte iti api saptami. Yukte syandane mahati, this all is saptami. Mahati ityasya pratipadikam kim? Mahat. Mahat. Mahat iti pratipadikam. Mahat iti pratipadikam स्यन्दनं महत् स्यन्दनं स्यन्दन इत्यस्य विशेषणं महत् स्यन्दनं तत्र पुल्लिङ्गे किमपि अस्ति चेत् स्यन्दनः अस्ति चेत् किं भवति महान् महान् इति भवति महत् इति प्रातिपदिकं परन्तु तस्य प्रथमा विभक्ति एकवचनं महान् इति भवति पुल्लिङ्गे नपुंसकलिङ्गे तु महत् एव and in स्त्रीलिङ्गे महती इति दीर्घ महती शब्दवत् महती इति अस्ति ओके स्थितौ इति अपि पुनः स्थितौ कौ स्थितौ पाण्डव माधव पाण्डवौ स्थितौ देयर आर टू सो स्थितौ स्थितौ इति स्था धातुः स्था तिष्ठ तस्य क्तान्त स्थित इति तो स्थितौ कौ पाण्डव माधव पाण्डवौ इति दिव्यौ स्थिति वा स्थिति किल विकारान्त स्थितौ स्थित्यां स्थितौ विकारान्त किल स्त्रीलिङ्ग स्थिति स्थितौ I thought it is ktanta. Sthitau. I think it is ktanta. Sthitau Madhava Pandavau. That way. Sthitau Madhava Pandavau. Book पुस्तके किम् अस्ति प्रथमा विभक्ति अस्ति हाँ सो स्थित इति पाण्डवः स्थितः अर्जुन माधवः स्थितः अतः माधव पाण्डवौ स्थितौ इति सो दैट इज क्तान्त स्थिति इति नास्ति तत्र स्थिति इकारान्तः स्त्रीलिङ्गः तत्र स्थितौ इति हाँ तदपि भवति सत्यं सत्यं तत् भवितुम् अर्हति लाइक ओनली इफ यू सी स्थितौ तत्र भवितुम् अर्हति स्थितौ वा स्थित्यां वा मतिवत् मत्याम् अथवा मतौ इति भवति तर्हि स्थितौ इति सप्तमी विभक्ति अपि भवितुम् अर्हति स्थितिः इति परिगण्यते चेत् परन्तु अत्र तु स्थितः इति अस्ति विशेषणरूपेण सो समानमेव दिव्यौ शङ्खौ इति अस्ति इदं सर्वम् इफ यू सी इदं सर्वं लिट् लकारे प्रथमपुरुष द्विवचने अस्ति अतः द्विवचनम् अत्र परिगणितं माधव पाण्डवौ इति परिगणितम् अतः दिव्यौ शङ्खौ इति सर्वम् अस्ति सो स्थितौ माधव पाण्डवौ दिव्यौ शङ्खौ प्रदध्मतुः मै स्लिप ऑफ टंग सॉरी अस्तु सो दिस इज व्याकरणम् नाउ व्हाट अन्वयः our favorite see here what is written the word pradadmatuhu is dvivachanam therefore the question pertaining to it should be in dvivachanam the karma padam in this shloka is also in dvivachanam so the question pertaining to it should also be in dvivachanam so when you are doing anvaya rachana you have to keep this in mind अष्टाध्यायी एव प्रदर्शयति अष्टाध्यायी दृश्यते वा okay stop share this is an exercise only okay शिक्षा मम ध्वनिः अधुना श्रूयते वा सम्यक् रीत्या श्रूयते ओके अस्तु देन् अन्वयरचना व्हाट इज द क्रियापदं प्रदध्मतुः दैट इज द प्रदध्मतुः कौ प्रदध्मतुः बिकॉज देयर आर टू माधवः पाण्डवः च कीदृशौ तौ सी स्थितौ सो इट इज द क्त प्रत्ययान्त स्थितौ इति स्थितिः इति तत्र स्थातिष्ठ इत्यस्य क्तिन् प्रत्ययः अस्ति बालाजी महोदय ओके सो स्थितिः इति क्तिन् इति प्रत्ययः अत्र क्त इति प्रत्ययः भूतकालार्थे तत्र स्त्रियां क्तिन् इति एकं सूत्रं तत्र स्त्रीविवक्षायां क्तिन् इति एकं प्रत्ययः भवति
तेन ककारस्य इकारस्य न ककारः गच्छति अपगच्छति केवलं ति इति अवतिष्ठते तत्र स्थिति इति भवति ओके सो दैट इज डिफरेंट कुत्र स्थितौ स्यन्दने कीदृशे स्यन्दने अस्तु स्यन्दने कीदृशे स्यन्दने महती स्यन्दने बिकॉज इट इज द विशेषणं पुनः कीदृशे युक्ते कैः युक्ते हैः युक्ते हयैः युक्ते क्षम्यतां हयैः युक्ते हय इज अ हॉर्स हयैः युक्ते हय इति युक्तमस्ति स्यन्दने हयः हयाः युक्ताः सन्ति मेनी हॉर्सेस् हयाः युक्ताः सन्ति कीदृशैः हयैः श्वेतैः हयैः सो horses there are white horses so श्वेतैः हयैः कौ प्रदध्मतुः शङ्खौ कीदृशौ शङ्खौ दिव्यौ शङ्खौ कदा प्रदध्मतुः ततः इति सिम्पल् अस्ति वेरी सरलम् एनी डाउट इन दिस अन्वयरचना एनीथिंग नॉट अंडरस्टूड महत् अत्र पुल्लिङ्ग एव भवति महोदय किं स्यन्दनम् इति नपुंसकलिङ्गे स्थितौ आमां अत्र स्थितौ स्थितः माधव पाण्डवौ पुल्लिङ्ग स्थितौ दैट इज वै पुल्लिङ्गे पुल्लिङ्ग तस्य विशेषणद्वयम् अस्तु then we will go to the 14th one I think maybe in the next chapter 6th one Na guni guninam veti. that is a subhashitam no Subhashitam. oh that we had in when I was in 10th grade na guni guninam vetti guni gunishu matsari guni cha gunaragi cha viralas सघोषोदात्तराष्ट्राणां what हृदयानि is 109 109 okay मम पुस्तके 110. okay अतः व्यवस्थितान् दृष्ट्वा no सघोषो previous Saghosho, page that is महोदय why that 13 number has come twice. So we will do both. 125 in Hindi. Saghosho iti praptam va sarvaihi. आम् Okay. Patatu. Kopi patatu. Anybody. सघोषोदात्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् सो ब्यूटिफुल लैंग्वेज अस्तु मालिनी महोदया पदविभागः वदतु अदृष्ट्वा वदतु यू डोंट हैव टू सी जस्ट लुक एट द श्लोक सः घोषः दार्थराष्ट्राणां हृदया म्यूट मध्ये अस्ति भवति धार्तराष्ट्राणां हृदयानि व्यवधारयत् व्यदारयत् व्यधारयत् नभः च पृथ्वीं च एव तुमुलः व्यनुनादयन् one word. Okay, Sandhis who will tell Ritesh Mohdaya सः घोषो विसर्ग संधि घोषः धार्तराष्ट्राणां सः घोषः कः संधि विसर्ग संधि विसर्ग लोप विसर्ग संधि तु लोप सत्यं किं भवति विसर्गस्य मृदु व्यञ्जनानि परन्तु विसर्गस्य किं भवति लोपः भवति लोपः भवति विसर्गलोपः घोषः
Then Ghoshaha, uktvam, and then guna. Ghosho. katham bhavati? Visarga uktvam bhavati, right? Uktam मृदुव्यञ्जनानि योजनेन उक्तं भवति, तदनन्तरं गुणः भवति। घोषो घोषो धार्तराष्ट्राणां हृदयानि वि अदारयत्। यण् सन्धि तत्र नभः च श्रुत्वं विसर्ग संधि, देन विसर्ग Sakaradeshah. सकारा भवति, सकार श्रुत्वं, राइट। देन पृथ्वीं चैव, पृथ्वीं नो च एव वृद्धि संधि तुमुलः, तुमुलः विसर्ग संधि गुण संधि। तदनन्तरं वि अनुनादयन्, अगेन यण संधि। 1 minute, just give me a minute. Prithvim chaiva, there is no sandhi there. Sorry, what? Cha adhikam eva. Huh? Cha adhikam eva. पृथिवीं चैव, चैव। तत्र कः किम् अस्ति तत्र? अनुस्वारः कथं भवति? अनुस्वार संधि। कथं भवति? व्यञ्जने परे अनुस्वारः। पृथ्वीम् पृथिवीमत् इति अस्ति, मकारः अस्ति तत्र, परन्तु तस्य अनुस्वारः भवति कथम्? अनुस्वारः भवति व्यञ्जने परे। व्यञ्जनं परे अस्ति चेत् तस्य अनुस्वारः भवति। तत्र एव इति आसीत् चेत् पृथिवीं मकारः तत्र दृश्यते। स्वरः परम् अस्ति चेत् मकारः दृश्यते। व्यञ्जनम् अस्ति चेत् तस्य अनुस्वारः भवति। अस्तु, व्यञ्जनम् अस्ति चेत् तस्य अनुस्वारः भवति। नौ पृथिवीं चैव, अत्र अनुस्वारस्य परसवर्णः अपि भवति विकल्पेन। सो अत्र पृथिवीं चैव इति परसवर्णः न कृतः, परसवर्णः न कृतः, परन्तु यदि भवतां विवक्षा अस्ति चेत् पृथिवी ञ, तत्र चैव अस्ति खलु, च इति अस्ति, चकारस्य अनुनासिक सवर्णः किं भवति? ञ इति भवति। च छ ज झ ञ, सो दैट ञ and पृथिवीं चैव इति तत्र संयुक्तरीत्या अपि लेखितुं शक्यन्ते। विकल्पेन भवताम् इच्छा नास्ति चेत् पृथिवीं चैव यथा अत्र लिखितमस्ति तथैव भवेत्। दिस् इस् आल्सो करेक्ट्, देट् इस् आल्सो करेक्ट्। अस्तु, सो दिस् इस् परसवर्णसन्धिः। अस्तु, अधुना तात्पर्यं बालाजी महोदय वदतु। दृष्ट्वा वदामि वा? वदतु। सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयते, नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्, वि अनुनादयन्। So Saha Goshaha Dhartarashtraanam. So when Sri Krishna and Arjuna, when they blew their conches, that actually so Dharayati means it's break or something like that. So it broke their hearts. Dhartarashtrana means Kauravanam. So it broke their hearts. After hearing the conch sound made by Arjuna and Krishna.
So that actually demoralized, I would say, the sound. So demoralized. So nabascha prithibim chaiva tumulo vyanonaadayan. Nabah ityukte आकाशः nabah is raja va? आकाशः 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 Akash, nabascha prithvi. So sky and prithvi Hmm. chaiva tumulo. So I think tumulo means this was shaking. Kampate. Ah, exorbitantly. Tumulo means huge, exorbitant. Hmm. Okay, it was like Echoed. reverberating. Tumulः Reverberating. Tumulः yuddhः we say. So Tumulः yuddhः Reverberating. means zabardast. Okay. Hmm. So reverberating entire sky and the earth. Hmm. Their conch, the sound of their conches. Hmm. So that tumultuous roar resounded in the heaven and the earth and rent the hearts of Dhritarashtra's son. अत्र So शङ्खध्वनिः केन कृतं? ध्वनिः केन कृतः? पाण्डव अपि च Krishna कृष्णः पाण्डवः. पाण्डवौ Pandavabhyam. कृतः ध्वनिः धार्तराष्ट्राणां हृदयानि व्यदारयत्. सः घोषः, तेषां घोषः धार्तराष्ट्राणां नाम धृतराष्ट्रस्य पुत्राणां or Dhritarashtrasya Jananam, you can say the people who were on the Dhritarashtra's side, Hridayani Vyadarayat, they torn apart. They were so like their hearts were like torn away because of that ghosha. And not only that, Nabhascha Prithivim cha Tumulo Vyanunadayan. It was a big like sound in the that was pervading through the whole the Nabha and the Prithvi and all the lokas and all. It was so huge. महोदय इदानीं व्यनुनादयन् इति शत्रन्तरूपं वा? सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्. बहुवचनं किल? Yes. No, घोषः व्यनुनादयन् हृदयानि व्यदारयत्. Right. So it is शत्रन्तरूपं. but it is nijanta shatranta. Nud iti dhatuः. Sorry, nad iti dhatuः. Nad iti dhatuः vyanunadayan. V plus anu plus nad plus nich plus shatru. Let us check. Vyadarayat. Nadam abhyakte shabde. Bhadi parsu. Yes. Nada ityasmat nadayan iti katham bhavati? Nijante nadayan iti bhavet. Satyam. Nijante nadayan iti bhavet. Pashyatu. Check karatu. Ashtadhyay madhye. Nada ityasya nijante kim bhavati? Nijante shatrante kim bhavati? Nadayan iti bhavati va? णिचिकृदन्ते इति अस्ति खलु तत्र पश्यतु. व्यनुनदन्. किं न अवगतम्? न शत्रन्त किं भवति? शत्रन्त व्यनुनदत् प्रातिपदिकम्. That without nijanta. Nadayat. Nadayat. That's what. Nadayat. So Vyanunadayat is V plus Anu. Plus Nadayat. Vyanunadayat. Vyanunadayan. So Ghoshaha Vyanunadayan. Iti. That's what. So if you open Nad Dhatuhu, ashtadhyay.com madhye, tatra Nichi Krudante iti asti. Nich Krudant. तत्र पश्यतु किं दृश्यते? व्यनुनादयत् इति प्रातिपदिकं. नादयन् व्यनुनादयन्ति व्यनुनादयत्.
करेक्ट्. सो अत्र व्यनुनादयन् घोषः पुल्लिङ्गे अस्ति, अतः व्यनुनादयन्. करेक्ट्. उत्तमं. सो नदद् इत्यस्य मालिनी महोदया अवगतं वा? लक्ष्मी महोदया? वि उपसर्गपूर्वकः, अनु उपसर्गपूर्वकः, नद् इति धातुः प्लस् णिच् प्लस् शत्रु इति सर्वमस्ति. ओके. देन् वाट् अबौट् व्यदारयत्? लङ् लकार महोदय हा, अदारयत् अदारयत्. परन्तु यदारयत् दारयत् अदारयत् कथम् अभवत्? धातुः कः, तस्य व्याकरणं किम्? अत्रापि निजन्तमस्ति. ओ दृ इति दृ हिंसायां पश्यतु, अस्ति वा? ध्रू दारयति इति इति अस्ति, दारयति. अष्टदे.com मध्ये दारयति इति टैप् करोतु. देन् यु विल् पुल् दट् रिसल्ट्. दृ हिंसायां दृङ् हा, आदरे हा. दृ दृ विदारणे दृ दृ हिंसायाम् अत्र, हा, दृ विदारणे अपि अस्ति खलु? दृ हिंसा अत्र आदरे दृ विदारणे विदारणे इति इति दट् इति इस् दृ स्वीकर्तव्यम्. हा, तर्हि तस्य वि इति उपसर्गपूर्वकः, वि इति प्लस् इत्यस्मिन् वि इति योजयन्तु. डिस्प्ले रिसल्ट्स्. विदारयति परस्मैपदे हा, विदारयति विदारयति. देन् तस्य लङ्लकारे किं भवति? व्यदारयत्. विदारयत् हा, that's the one. उभयपदी सो वि उपसर्गपूर्वकः दृ विदारणे. दृ इति कृ इति अस्ति खलु? कृ डुक्रुयिकरणे कृ. That is only one C below the k. Here you have to take 2C. Double दीर्घ ऋकारः. दीर्घ ऋकारः अस्ति. दृ इति अस्ति. ओके, रिमेम्बर् दिस्. दृ इति अस्ति. दृ इति नास्ति, दृ इति अस्ति. सो दीर्घ हा, दीर्घ ऋकार दीर्घ ऋकारः. दृ इति, like the, and below that the, you have to write this small c twice, one below the other. Okay, so that is dru vidarane. And vi upasarga purvakah dru vidarane tasya nijant tasya lam lakarah prathama purushah ekavachanam. व्यदारयत्. नहीं, क्या है वो? व्यदारयन्, दारयत् व्यदारयत् okay. व्यदारयत् हाँ, प्रथम पुरुष एकवचने व्यदारयत्. बिकॉज सः घोषः व्यदारयत्, राइट? सो घोषः इत्यस्य अन्वयः अस्ति तत्र. सः घोषः व्यदारयत्. सो व्यदारयत् इस् द क्रियापदं स्वीकर्तव्यं. तस्मात् अनन्तरं तस्य अन्वयम् अग्रे अग्रे करणीयम्. सः व्यनुनादयन् घोषः व्यदारयत्. व्यनुनादयन्, परन्तु किं व्यनुनादयन्? तत्र कर्म भवेत्. नभः पृथिवीम् अपि च धार्तराष्ट्राणां हृदयानि. नो, धार्तराष्ट्राणां हृदयानि तु व्यदारयत्, परन्तु नभः पृथिवीं व्यनुनादयन्, धार्तराष्ट्राणां हृदयानि व्यदारयत् इति. सत्यं खलु? आम्. अत्र अन्वयरचना अस्ति. दीपक महोदय पठतु अन्वयरचना. व्यदारयत् कः व्यदारयत् सघोषः, कीदृशः घोषः, तुमुलः घोषः, किं कुर्वन् व्यदारयत्, शब्दान्त प्रयोगम्. व्यनुनादयन् व्यदारयत्, किं व्यनुनादयन् नभः, पुनः कां व्यनुनादयन् पृथिवीं च एव. कानि व्यदारयत्, हृदयानि व्यदारयत्, केषां हृदयानि, धार्तराष्ट्राणां हृदयानि. उत्तमं. तर्हि अत्र वि इति उपसर्गः अस्ति. वि इति विशेषेण, नाम तुमुलरीत्या. बहु इति आल्सो विशेषेण, टू मच.
that way. So to highlight that action, it is visheshena or prakarshena. We say pranidarayat or pranidapayat or pranadayan. That vi is for the enhancement of that action. That action is done in a enhanced way. That is what vi अथवा प्रकर्षेण विशेषेण इति उच्यते. अस्तु. Then the next one, 14th one. शत्रन्तमिति ज्ञातं Huh? व्यनुनादेन शत्रन्तमिति ज्ञातं कस्य विशेषणं व्यनुनादेन अस्ति घोषः. घोषः Hmm. व्यनुनादेन घोषः Hmm. अस्तु. Next one. मालिनी महोदय पठतु. 14th. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्धाम्य पाण्डवः. रुद्यम्य. हाँ, धनुरुद्यम्य पाण्डवः. पुनः एकवारं पठतु. अनुष्टुप् अथ छन्दे गातुमिच्छति वा? अथ That is also. व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शास्त्रसम्पाते धनुरुद्धाम्य पाण्डवः. धनुरुद्यम्य पाण्डवः. धनुरुद्यम्य पाण्डवः. उत्तमम्. अत्र सर्वत्र अनुष्टुप् एव अस्ति. तथैव पठनीयम्. अस्तु. अत्र बालाजी महोदय, गो अहेड्. पदविभागः. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शास्त्रसम्पाते शस्त्रसम्पाते. क्षम्यतां शस्त्रसम्पाते धनुरुद्यम्य सो धनुः उद्यम्य धनुः उद्यम्य पाण्डवः. अत्र बहु किमपि नास्ति, केवलं धनुः उद्यम्य सो धनुः तत्र विसर्गस्य लोपः रेपः. क्षम्यताम् उद्यम्य ल्यप् प्रत्ययः किल. सत्यम्. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः. कः अर्थः? अत्र ओके, सन्धयः. धनुः उद्यम्य इति एव अस्ति खलु? ओके, नथिङ्ग् मोर्. अस्तु. तात्पर्यम्? अथ व्यवस्थिता मम क्रमः वा अन्य कोऽपि? एपि वदेत्. एनिबडि? रितेश महोदय वदतु. लक्ष्मी महोदय वक्तुम् इच्छति वा? अस्तु. रितेश महोदय वदतु. गो अहेड्. अथ व्यवस्थितान् दृष्ट्वा, having seen arrangement, व्यवस्थितान्, धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुः उद्यम्य पाण्डवः. Okay, here the 15th shlok also needs to be taken into account because both are together. तत्र उभयोः संयोगेन एव तत्र अन्वयः वक्तव्यमिति अस्ति. तर्हि ऋषिकेशं तदा वाक्यमिदमाह महीपते सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युतः. मेच्युत, नाट् मेच्युतः, मेच्युत. सः ऋषिकेशं तदा वाक्यम् इदम् आह. अत्र एव केवलम् अस्ति, वाक्यम् इदम् आह महीपते सेनयोः उभयोः मध्ये. अत्र सर्वत्र विसर्गस्य रेफः एव. सेनयोः रुभयोः इति अस्ति. तत्र रेफ इति विसर्गस्य रेफः अभवत्. सो सेनयोः उभयोः मध्ये तत्रापि विसर्गस्य रेफः.
रथं स्थापय मेच्युतः अत्र किम् अभवत् अनुस्वार रथम् अनुस्वारसन्धिः हा तत्र मेच्युतः मेच्युत इत्यत्र किं भवति पूर्वरूपसन्धि पूर्वरूपसन्धि करेक्ट मे अच्युतः अच्युतः इति मे अच्युत इति अच्युत पूर्वरूपसन्धि अच्युत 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 कृष्णस्य नाम लिट् लकार I think नो she, सम्बोधन प्रथम कृष्णस्य नाम अच्युत अच्युत I think Mahodaya dropped ओ off. हे अच्युत हे कृष्ण हाँ She dropped off. हाँ she's dropped off. Probably joined back. अच्युताय नमः अनन्ताय नमः जानाति वा रितेश महोदय अच्युताय नमः दीपक महोदय अहं वो स्लैड्स् कृतवान् दृष्टवान् महोदय. अस्माकं कक्षायां कथं चलति भवतः कोऽपि वर्गः प्लेलिस्ट् स्थापयतु Is it in this, this same Ratam Stapaya, that is same, no? If we want to do, we can do it as Anuswar Sandhi. Otherwise, we can just leave it. नो Same नो way. विकल्पेन नास्ति Vikalpen Nasti. विकल्पेन नास्ति व्यञ्जने परे अनुस्वारः भवति स्था स्था Stha. स्वरः अस्ति चेत् Vikalpah asti. मकारः न मकारः स्वरः अस्ति चेत् मकारः दृश्यते स्वरः नास्ति अनुस्वरः भवति No, that is vikalpam Mahodaya uktavati of this Purva Savarna. Purva Savarna. That is vikalpena. So Rishikesham, this we saw, Mechuta is a Purvarupa Sandhihi. So now how is the Anvaya? The Tatparyam kim bhavati? Atra likitam asti. We will read that. Kaha patati? Balaji Mohdaya patatu. O great king. O great king, on seeing the sons of Dhritarashtra who were standing in array when the weapons were about to strike, Arjuna, the monkey bannered, raised his bow and spoke these words to Sri Krishna, Rishikesha. O Achyuta, park my chariot in between the two armies. Till now, okay. So this is how the both like उभयोः श्लोकयोः अन्वयः अत्र अस्ति तात्पर्यमिति अस्ति अत्र. Right? When we read it in English, it sounds like Sounds simple. English drama. Yeah. So here are points to be, till now you have learned about the analyzed sentence by recognizing the words Vakya Vishleshanam. Here are the few points to take a note of this in this connection. Those words that end in ting, gachati, agachat, tvanta, also denote a kriya. Okay, this all we know, right? So tvanta, lyabanta, they indicate asamapta kriya. Ting asti chet, that kriya which has come to an end. Tvanta, Lyabanta, Tumunanta, this is also kind of, they show you the Kriya, that they indicate the Kriya, but that Kriya is not yet over. It is the Asamapta Kriya. The Kriya is still going on, or just after the Kriya, or just before the Kriya, or for the Kriya. Tumunanta refers to the Uddesha Kriya, right? So, in this column, Kriya and the category to which they belong is indicated in brackets as Tvanta. Okay. The words that come in the column named Kaha are Kartrapadani, and these are ending in Prathama Vibhakti. Similarly, the words in the column Kam, Karmapadani, ending in Dvitiya Vibhakti. In the same way, all the words in the other Vibhaktis are also grouped in different forms. Okay. So they have done some tabular form of this Anvaya.
Anvaya we were seeing in one line, right? First the Kriya Padam, then Kaha, and then Kena, Kidrushaha, and all that. Here they have separated it in a tabular form. So, Aha is also a Kriya. Aha, Bru iti dhatuhu, Aha iti Kriya. Kaha, Kapidhvajah, Pandavah. Kapidhvajah, Pandavah, Yesham Dhvaje, Kapihi asti. Kapidhvajah, Pandavah. Kam Rishikesham. So the Arjuna said to Krishna, atah Arjuna Kapidhvajah Pandavah Rishikesham idam vakyam ah iti. Kada pravrittehe shastra sampate iti. So now there is another kriya which is called drishtva, which is drish dhatuhu, drishtva. Why they are doing this in? Because there are more than one kriya. Aha, drishtva, and that too in different forms. Drishtva is tvanta, udyamya is lebanta, sthapaya is lot lakar kalu? Yeah. Sthapaya iti. Sthapaya lot lakar. Lot lakar. So this is all they have purposely given in the tabular form just for the sake of understanding. So we will read this. There are two main verbs in the shloka above. Accordingly, there are two sentences. So two main verbs, so two sentences. Ah is the said or spoke. Bru iti dhatu. Bru vyaktayam vachi, I think. This is the dvikarmaka kriya. Hence, there are two karma padam. First, to whom it is said and what is said. So, Rishikesham, Arjunaha, Rishikesham aha. Kim again, punah, kim aha, idam vakyam aha. Right? Arjunaha, Rishikesham, idam vakyam aha. So, idam vakyam and also Rishikesham are both in Dvitiya Vibhakti. So, Dvikarmakaha asti. Aha iti kriyapadam. Dvikarmakaha iti uchyate atra. Pravrittehe shastra sampate. Here, both the words are in Saptami Vibhakti. The expression means when the missiles were about to fall. This is the Sati Saptami. We are going to see this. Pravrittehe Shastra Sampate. So when the war is now going to begin, when there will be with the Shastras, they are going to fight the wars. When they are pravritta for that Shastra Sampata, that time, what happens is the next thing. So that time, this usage of Saptami denotes time and is known as Bhava Lakshana Saptami. It is also called Sati Saptami. You will learn more about this in the coming lessons. So we are going to learn about this. But I saw that it is falling into the second semester. So after this. Okay, so now Anvaya Rachana, how it becomes? Mahipate is the Sanjaya's address to Dhritarashtra. So Sanjaya, there is a conversation between Sanjaya and Dhritarashtra. So Mahipatihi is the Raja or the Bhupatihi. So Mahipate is the Sambodhanam. Mahipate is the Sanjay addresses to Dhritarashtra. Aha, kim kriyapadam, kaha pandavah, kidrishah pandavah, kapidhvajah, kam aha Rishikesham. This all Sanjay is telling to Dhritarashtra that Pandavah Arjunah Rishikesham aha iti Sanjayah Dhritarashtram vadati. So, Kidrishah Pandavah Kapidhvajah Pandavah kam aha Rishikesham aha kim aha idam vakyam aha kim krutva aha drishtva aha kada drishtva atha, that is now, kan drishtva dhartarashtran drishtva, kidrishan dhartarashtra, this is like a big tale, kidrishan dhartarashtran vyavasthitan punah kim krutva aha udyamya, kim udyamya dhanuhu kada aha tada atha pravritte, kasmin pravritte shastra sampate. So now this is over. Ghattaha we say, or one section is over. In the whole Anvaya Rachana of these two shlokas, one section is now over. So now Arjuna's address to Krishna. He says Achyuta. Arjuna's address to Krishna. Sthapaya iti. Arjuna telling Krishna. Sthapaya. Kaha sthapaya?
Tvam sthapaya. Adhyartham. This is not given. So what is not given, but still we can understand. So that means it is adhyartham. So tvam sthapaya. Sthapaya iti asti khalu. भवान् अस्ति चेत् स्थापयतु इति भवेत् परन्तु अत्र स्थापय इति अस्ति अतः त्वम् इत्यस्य मध्यम पुरुषे अध्याहारः भवति त्वम् इति अध्याहृतम् कं स्थापय रथं स्थापय कस्य रथं मे दिस् इस् मे इस् वाट् विभक्ति षष्ठी विभक्ति षष्ठी विभक्ति मे रथं मम रथः मम रथं स्थापय कुत्र स्थापय मध्ये कयोः मध्ये सेनयोः मध्ये कीदृशयोः सेनयोः उभयोः सेनयोः सो उभयोः सेनयोः मध्ये मे रथं स्थापय you should go from down to up in one sequence you get a sequence of the sentence उभयोः सेनयोः मध्ये मे रथं स्थापय इति हे अच्युत so he is asking Krishna to take keep the ratha in between the two senas and this is all Mahipate Sanjaya's address to Dhritarashtra. Udyamya iti ekam kriyapadam asi. All others too, it's okay. Like I don't see anything difficult in that. Anything difficult? Anything you find difficult? All looks simple, isn't it? दृष्ट्वा इति दृशपश्य धातुः तस्य त्वान्त इति अस्ति सो दृष्ट्वा उद्यम्य इत्युक्ते उद्यम्य तदेव उद्यम्य इति किं कीदृशः धातुः इति द्रष्टव्यम् उत् इति उपसर्गपूर्वकः भवेत् यम्य इति भवेत् यत् यम् धातुः लेट् मी चेक् ल्यबन्तरूपम् इति ल्यबन्तमस्ति सत्यम् यम् इति उपरमे इति एकमस्ति टु स्टाप् टु रेसिस्ट् उपरमे यम अपरिवेशणे इति अपि एकमस्ति that is उपवास रखना न खाना that should not be here यम उपरमे that is to stop resist hinder that is one and यम परिवेशणे स्वाधीन रखना काबू में रखना पोषण करना खाने को देना to keep under control so किम उद्यम्य इति अस्ति खलु धनुः उद्यम्य इति अस्ति so उत उपसर्गपूर्वकः to stop the yes ratha in उभयोः सेनयोः उभयोः स्थापय no that is स्थापय यत् इति दत्तं यत् see यत् इति दत्तं ल्यप् अपि तदेव भवेत् खलु ल्यप् अपि उद्यम्य इति अस्ति लप् उदत्य उद्यम्य द्वौ उदत्य कथं भवति नीड् टु सी उदत्य इति तत्र कानिचन सोपानानि सन्ति यस्य हलः इति सर्वम् अस्ति but we are interested in udyamya so see udyamya is lyap so ud upasarga purvakah yam what is that uparame dhatuh tasya yam iti pratyayah sorry lyap iti pratyayah अस्तु अस्तु महोदय अथ तत्र कदा दृष्ट्वा अथ इत्युक्ते कदा दृष्ट्वा अथ इत्यस्य अनेकाः अर्थाः सन्ति अनेके अर्थाः सन्ति अथ इति मङ्गलार्थके अपि भवति अथ इति ओम अथवा अथ इति ओम अथवा अथ सुन्दरकाण्डम् अथ रामायणम् इति so now we begin that in that meaning also it happens so it doesn't have one particular meaning it is used in different meanings in different contexts
सो कदा दृष्ट्वा अत्र तु इदानीम् अथवा अधुना इत्यर्थे भवेत् इति मन्ये। अस्तु अस्तु अस्तु, अत्र स्थगयामः अद्य। अग्रिमे शनिवासरे मिलामः। तत्र अग्रिमे शनिवासरे सन्धयः वयं कुर्मः। सतिसप्तमी we will keep in the next semester because it is scheduled for next semester only. So right now it is not there. So we will do some of the sandhis. So at the end of the book, I'll show you there is sandhis are given all in one shot. It's very good. I saw it day before yesterday. भवन्तः अपि द्रष्टुं शक्नुवन्ति। एट् द एण्ड् अस्ति लौकिकविषयाः। हियर् सी हियर् विसर्गसन्धिः व्यञ्जनसन्धयः स्वरसन्धयः। सन्धयः इति 7th व्हाट् इस् दिस् पेज् नम्बर्? पृष्ठसङ्ख्या का अस्ति? 191 इति अस्ति। 191 पृष्ठसङ्ख्यायां तत्र सर्वे सन्धयः दत्ताः सन्ति। Please have a look. Okay, all in one shot. It's a very good compilation of all sandhis. You get sandhis in one shot. It's very good. Okay, so we will discuss the next 2-3 sandhis in the next varga and Sati Saptami for the next. But for the Sati Saptami, we do require Shatranta and Shanajanta, so don't forget Shatranta, Shanajanta. Okay. अस्तु, समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः, सर्वेषां धन्यवादाः। अग्रिमे वर्गे मिलामः। श्रीगुरुभ्यो नमः। धन्यवादः। गुरुभ्यो नमः। भवती पुनः आगतवती वा? न अहं मुम्बै नगरे अस्मि। वीडियो दृष्ट्वा विचारयति कि भगिनी आगतवती इति। न I did something for my internet. Awesome. I found some solution at the end of the day. Finally, I was so even 1 minute. Let me just. I don't find this record. Where is this record? Okay. Not able to stop recording. Start cloud recording. Why? Request to record to this. Why should I request? I am the host, right? Yeah. I don't know. Oh, my host status is gone. Balaji Mohoday is host. Oh, okay. You stop the recording, Balaji No, Mohoday. when you exited, I think Balaji Mohoday got the Oh, okay. Oh, access. Okay. Stop the